रेकार्डिंग श्री गुरुभ्यो नमः। लघुशब्देन्दु शेखरः। कारक विभक्तेः बलवत्वात् द्वितीया इत्युक्ते कारक विभक्तिः प्रकृते चतुर्थी, उपपद विभक्तिः प्रकृते चतुर्थी, कारक विभक्तिः प्रकृते द्वितीया। कारक विभक्तेः बलवत्वात् द्वितीया इत्युक्ते द्वितीया कारक विभक्तिः, अतः कारक विभक्तेः बलवत्वात् द्वितीयायाः बलवत्वं कस्य अपेक्षया? उपपद विभक्तेः चतुर्थ्याः अपेक्षया। तत् किम् अस्ति तत् सर्वं जानीमः। परिभाव्य इति तच्छब्दस्य बुद्धिस्थ परामर्शकत्वात् प्राचा मुक्तिः तिरस्कृत्य इत्यर्थः। परिभाव्य इति शब्दस्य तिरस्कृत्य इत्यर्थः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य इति विद्यते। परिभाव्य शब्दस्य तिरस्कृत्य इत्यर्थः। तिरस्कृत्य इत्युक्ते कम् अथवा किं तिरस्कृत्य इति कर्माकाङ्क्षा। तर्हि तदुक्तिः तिरस्कृत्य, तदुक्तिः द्वितीया बहुवचनं। तदुक्तिः इत्यत्र तावत् तेषाम् उक्तिः इति, तेषाम् इत्यत्र तच्छब्दः विद्यते। तेषाम् उक्तिः तिरस्कृत्य इत्युक्ते प्रकृते मुनित्रयं नमस्कृत्य इति मुनित्रयशब्दः एव प्रकृतः, मुनित्रयमेव प्रकृतं। तर्हि सामान्यतः तच्छब्दस्य प्रकृतपरामर्शित्वं विद्यते इति कारणात् तच्छब्दः प्रकृतमेव इति कारणात् मुनित्रयोक्तिः तिरस्कृत्य इत्यर्थः भवेत् किल। अतः नागेशः वदति तथा न, अत्र विद्यमान तच्छब्दः प्रकृतपरामर्शी न, प्रकृतार्थपरामर्शी न, अपि तु बुद्धिस्थार्थपरामर्शी। बुद्धिस्थम् अर्थं परामर्शति इति कारणात् बुद्धिस्थपरामर्शी। बुद्धिस्थः बुद्धौ के तिष्ठन्ति इति पृष्टे प्राचा मुक्तिः। ये प्राञ्चः तेषां तिरस्कार्याः याः उक्तयः ताः तिरस्कृत्य इत्यर्थः। तच्छब्दस्य बुद्धिस्थपरामर्शकत्वात् एवञ्च तच्छब्दस्य प्रकृतपरामर्शित्वमपि विद्यते, प्रकृतपरामर्शकत्वमपि विद्यते। तथापि प्रकृते बुद्धिस्थपरामर्शकत्वं स्वीक्रियते। स्वीकारात् प्राचा मुक्तिः तिरस्कृत्य इत्यर्थः। मुनित्रयोक्तिः अथवा ननु इदानीं तावत् तच्छब्दस्य बुद्धिस्थपरामर्शित्वापेक्षया प्रकृतपरामर्शित्वम् एव बलवत् इति यदि उच्यते, न्यायः कथं भवति इत्युक्ते यत्र तच्छब्दः प्रयुज्यते ततः पूर्वत्र कोऽपि अर्थः न निर्दिष्टः, तदानीं तस्य तच्छब्दस्य बुद्धिस्थपरामर्शकत्वं साधु। यत्र तावत् कश्चन अर्थः निर्दिष्टः, किञ्चित् पदं प्रयुक्तं, तर्हि तादृशस्थले तच्छब्देन प्रकृतपरामर्शकत्वमेव उचितम् इति यदि केचन वदेयुः, तस्मिन् पक्षे वयं किं कुर्मः? तच्छब्दस्य प्रकृतपरामर्शकत्वम् अङ्गीकृत्य तच्छब्देन मुनित्रयोक्तिः, तदुक्तिः, तत् मुनित्रय उक्तिः, मुनित्रयोक्तिः। इदानीं परिभाव्यशब्दस्य विचार्य, सम्यक् विचार्य इत्यर्थः। परन्तु बालमनोरमायां व्याख्या अन्यथा विद्यते। मुनित्रयोक्तिः विचार्य इत्यर्थो वा। परिभावस्तिरस्क्रियेति कोशात् तिरस्कारार्थकस्य धातोः विचारार्थकत्वेपि न बाधकं धातूनाम् अनेकार्थकत्वात्। इदानीं कश्चन ननु तत्र शब्दशक्तिः, शब्दस्य कस्मिन् अर्थे शक्तिः इत्यत्र यथा वा लोकव्यवहारः प्रमाणं तद्वत् कोशः अपि प्रमाणं। शक्तिग्रहं व्याकरणोपमान कोशाप्तवाक्याद् व्यवहारतश्च
वाक्यस्य शेषाद् विवृतेर्वदन्ति सान्निध्यतः सिद्धपदस्य वृद्धाः। शक्तिग्रहं वदन्ति वृद्धाः शक्तिग्रहं वदन्ति। शक्तिग्रहः पदस्य स्वपदार्थेन साकं यः सम्बन्धः विद्यते सः सम्बन्धः शक्तिः सामान्यतया। तस्याः शक्तेः ग्रहः ज्ञानं शक्तिज्ञानं केन केन भवति इति पृष्टे व्याकरणेन पदपदार्थसम्बन्धज्ञानं भवति, शक्तिग्रहः भवति। उपमानेन भवति, गोसदृशः गवयः इत्युक्ते गवय शब्दस्य गोसदृश पशौ शक्तिः इति जानाति किल, अतः उपमानेन पदपदार्थशक्तिं जानाति। व्याकरणोपमानकोशं पठित्वा कथम् अमरा निर्जरा देवास्त्रदशा विबुधाः सुराः इति पठिते तत्र देवाः इति शब्दं जानाति, शब्दार्थं जानाति। तत् सहपाठात् निर्जरशब्दस्यापि देवाः इत्येव अर्थः इति निश्चिनोति। एवं कोशात् जानाति, कोशाप्तवाक्यात् आप्तवाक्यं निर्जराः इति शब्दस्य देवाः इत्यर्थः इति कश्चन वदति, आप्तोक्त्या शक्तिग्रहः भवति। व्यवहारतः व्यवहारं पश्यति, व्यवहारात् शक्तिज्ञानं सम्पादयति। वाक्यस्य शेषात् वाक्यशेषः इति कश्चन विद्यते। वाक्यशेषस्य यः अर्थः तमर्थम् आदाय प्रकृतस्य प्रधानवाक्यस्य अर्थं निश्चिनोति। अक्ताः शर्कराः उपदधाति तदेव प्रसिद्धम् उदाहरणं मीमांसायाम्। अक्ताः शर्कराः उपदधाति, शर्कराः इत्युक्ते द्रविडभाषायां कूडाङ्कल् इति वदामः, तदेव शर्करा। शर्कराः निदधाति। कीदृशशर्कराः? अक्ताः इत्युक्ते सिक्ताः। सिक्ताः इत्युक्ते केन सिक्ताः इति तत्र नास्ति। सेचनं तावत् जलेनापि भवति, तैलेनापि भवति, घृतेनापि भवति, अथवा अस्माकं लाला विद्यते एच्चिल्, लालयापि सेचनं भवति, एवं भवति किल। अथवा अश्लेषं न वक्तव्यं, मूत्रेणापि कदाचित् सम्भवति। एवं बहुभिः प्रकारैः शर्करायाः अक्तत्वं सम्भवति। परन्तु तत्र वाक्ये अक्तशब्दस्य किं करणकम् अञ्जनम् इति नास्ति। समीपे अन्यद्वाक्यं विद्यते, तेजो वै घृतम् इति अस्ति। एतद्वाक्यं तस्य वाक्यस्य शेषभूतं वाक्यम्। अत्र पश्यति घृतं स्तौति इदं वाक्यं। घृतं तावत् तेजः अस्ति इति घृतं स्तौति इदं वाक्यं। तत्र वाक्ये अस्माकं संशयः अक्ताः इत्युक्ते केन अक्ताः इति। शेषवाक्ये तावत् घृतस्य प्रशंसा क्रियते, तेन किं निश्चिनोति, तत्र सेचनार्थं द्रवपदार्थापेक्षा विद्यते। प्रकृते द्रवपदार्थेषु अन्यतमस्य घृतस्य प्रशंसा विद्यते। तर्हि अक्ताः इत्युक्ते घृतेन अक्ताः। तर्हि वाक्यशेषम् आदाय अक्तशब्दस्य, तत्र विद्यमान अक्तशब्दस्य घृताक्ते पदार्थे सम्बन्धः विद्यते इति शक्तिं गृह्णाति। वाक्यस्य शेषात् विवृतेः वदन्ति। विवृतिः रामः अनुत्तमः इति अस्ति। रामायणे रामस्यैव प्रशंसा कृता, रामः उत्तमः किल। कथं वा रामः अनुत्तमः इति वाल्मीकिः वदति, अन्यः कोऽपि अस्तु इति चेत् विवरणं करोति। न विद्यते उत्तमः यस्मात् सः इति विवरणं करोति। एवञ्च विवरणवाक्यात् अनुत्तमशब्दस्य अधिक उत्तमरूपे अर्थे शक्तिः इति गृह्णाति। शक्तिग्रहं व्याकरणोपमानकोशाप्तवाक्यात् व्यवहारतश्च वाक्यस्य शेषाद् विवृतेः वदन्ति सान्निध्यतः सिद्धपदस्य वृद्धाः। सिद्धपदस्य सान्निध्यात् इत्युक्ते
द्वे पदे स्तः तत्र एकस्य पदस्य अर्थं जानाति, अन्यस्य पदस्य अर्थं न जानाति। एवञ्च यस्य पदस्य अर्थं जानाति तम् आदाय तस्य साहाय्येन समीपे विद्यमानस्य अनभिज्ञातार्थस्य पदस्य अर्थं निश्चिनोति। एतत् किमर्थं? सिद्धपदस्य सान्निध्यात् शक्तिग्रहं भवति। एतदर्थम् अहं एवमेव वदामि। अन्यत् किमपि अस्ति, इदानीं न स्मरामि। मैंगो ग्रोव इति वदति। मैंगो शब्दस्य आम्रम् इति अर्थं जानाति, ग्रोव नाम किमिति न जानाति। परन्तु मैंगो शब्दः कथमस्ति? सिद्धपदम् अस्ति इत्युक्ते ज्ञातार्थः विद्यते। तस्य सामीप्यं ग्रोव इत्यस्य विद्यते इति कारणात् ग्रोव नाम वनम्, आम्रवनम् इति निश्चिनोति। अवगतं वा? एवं रीत्या सिद्धपदस्य सान्निध्यात् अर्थनिर्णयः। सान्निध्यतः सिद्धपदस्य वृद्धाः इति। तत्र कोशः प्रधानः। कोशे तावत् अनादरः, परिभवः, परीभावस्तिरस्क्रिया, अनादरः, तिरस्क्रिया, परिभावः इति अस्ति। तर्हि परि इति उपसर्गपूर्वकधातोः तिरस्काररूपः एव अर्थः। तर्हि परिभाव्य इत्युक्ते तिरस्कृत्य इत्येव अर्थः। एवञ्च तदुक्तिः इत्यत्र मुनित्रयोक्तीनां तिरस्कारः तावत् असङ्गतः। अत्र यदि तेषाम् उक्तिः तिरस्करोति तर्हि किमर्थं तद्व्याख्याति अयम्? एवञ्च सः अर्थः अनुचितः। एवञ्च तच्छब्देन मुनित्रयस्य ग्रहणं न स्यात्। एवञ्च तच्छब्देन प्राचाम् उक्तीनामेव ग्रहणं स्यात् इति यदि वदति तदानीं नागेशः वदति तस्मिन्नपि पक्षे परिभावशब्दः तिरस्कारार्थकः कोशेषु प्रसिद्धः इति कारणात् तिरस्कारार्थस्वीकारे मम कोऽपि क्लेशः नास्ति। तिरस्कारार्थस्वीकारे तच्छब्दस्य प्राचीनार्थपरत्वं भवति, अङ्गीकरोमि। परन्तु अत एव परिभावरूपः एव अर्थः स्वीकार्यः इति निर्बन्धः नास्ति। धातूनाम् अनेकार्थत्वात् विचार्य इत्यर्थस्वीकारे अपि क्लेशः नास्ति, उभयं भवतु इति वदति। परिभावस्तिरस्क्रियेति कोशात् तिरस्कारार्थकस्य धातोः विचारार्थकत्वेपि न बाधकं किञ्चित्। किं कारणं? धातूनाम् अनेकार्थत्वात्। अत एव परौ भुवोवज्ञाने इति संगच्छते। एतेन किमस्ति? परौ भुवः अवज्ञाने किमस्ति? सूत्रं स्वीकुरु। इदानीं तत्र परौ भुवोवज्ञाने परिशब्दे उपपदे भवतेः धातोः विभाषा घञ्प्रत्ययः भवति अवज्ञाने गम्यमाने। इदानीं घञ्प्रत्ययः परौ भुवः अवज्ञाने, परौ सप्तमी विभक्तिः। तर्हि परि इति उपसर्गे उपपदे सति समीपस्थं पदं स्यात्। भुवः भूधातोः परत्र घञ्प्रत्ययः भवति। तर्हि घञ् अकारः ञित् भू वृद्धिः भौ आ भाव आभाव परिभावः इति भवति। कदा इत्युक्ते अवज्ञाने, अवज्ञानरूपे अर्थे गम्यमाने। अवज्ञानं नाम तिरस्कारः। परिशब्दे उपपदे भवतेः धातोः विभाषा घञ्प्रत्ययः भवति विकल्पेन अवज्ञाने गम्यमाने। अवज्ञानम् असत्कारः, परिभावः परिभवः। अवज्ञाने इति किं? सर्वतः भवनं परिभवः इति वदति। अवगतं वा?
इदानीं वदति अयं यदि त्वदुक्तरीत्या परिपूर्वकभूधातोः सदा तिरस्कारः एव अर्थः तर्हि पाणिनिः अवज्ञाने इति न वदेत्। सः किं वदेत्? परिधातुपूर्वकभूधातोः घञ् प्रत्ययः भवति अवज्ञानरूपे अर्थे। यदि सदा धातोः अवज्ञानमेव अर्थः तर्हि अवज्ञानपक्षे इति न वदेत्, सदा एव स्यात्। एवञ्च अवज्ञानपक्षे एव इति यतः वदति तेन ज्ञायते परिपूर्वकभूधातुः अवज्ञानभिन्नार्थे अपि भवति। एवञ्च अवज्ञानभिन्नार्थे परिभवः एव, अवज्ञानरूपे अर्थे परिभवः परिभावः इति एतदुभयम् इति एवं भेदः। अत एव पारौ भुवोऽवज्ञाने इति सङ्गच्छते। एतेन स्वग्रन्थस्य प्राचीनग्रन्थैः अगतार्थता समूलत्वं च ध्वनितम्। इदानीं तदुक्तिः परिभाव्य इत्यत्र प्राचीनविषयाणां विरुद्धानां तावत् तिरस्कारं कृत्वा, एवञ्च प्राचीनग्रन्थाः प्रक्रियाकौमुदी इत्यादयः तैः ग्रन्थैः अयं ग्रन्थः गतार्थः न। किं कारणं? तेषां ग्रन्थानां किं खण्डनं क्रियते अत्र। किञ्च मुनित्रय उक्तिः सम्यक् विचार्य तदनन्तरं खण्डनम्, एतदुभयं क्रियते। एवञ्च तादृशविचारः तत्र नास्ति, मुनित्रयोक्तिविचारः नास्ति, अत्र अस्ति। तेषां ग्रन्थानां खण्डनमत्र उपलभ्यते इति अगतार्थोऽयं ग्रन्थः। एतेन स्वग्रन्थस्य प्राचीनग्रन्थैः अगतार्थत्वं तदुक्तिः परिभाव्य इति कथनात् स्वग्रन्थस्य समूलत्वमपि ध्वनितं। तैः तावत् मुनित्रयोक्तिः उल्लङ्घ्य व्याख्या कृता। मया तावत् मुनित्रयोक्तिः विचार्य, इत्युक्ते मुनित्रयोक्तयः एव मम मूलभूताः इति तदुभयं ध्वन्यते, समूलत्वं च ध्वनितं। तदनन्तरं भाविनोऽपि बुद्ध्याः विषयीकरणात् इयमिति निर्देशः। वैयाकरणसिद्धान्तकौमुदी इयम् इति इदं शब्दः। इदं शब्दः कस्मिन् अर्थे? इदमस्तु सन्निकृष्टम्। इदमः इति षष्ठी विभक्तिः। इदमः रूपं सन्निकृष्टं। रूपशब्दः शास्त्रेषु कदाचित् अर्थपरतया प्रयुज्यते, कदाचित् रूपशब्दः शब्द अनुपूर्विपरतया प्रयुज्यते। स्वं रूपं शब्दस्य इत्यत्र स्वशब्देन अर्थः आत्मीयवाचिना अर्थः गृह्यते, रूपशब्देन शब्दः गृह्यते। स्वरूपम् इत्यत्र तावत् अनुपूर्वी एव गृह्यते, कदाचित् एवं बहुविधं विद्यते। अत्र तावत् किमिति न सुन्ननानिद इदमस्तु सन्निकृष्टम्। इदमस्तु सन्निकृष्टं समीपतरवर्ति चैतदो रूपं, रूपशब्दः अत्र। इदमः रूपं सन्निकृष्टम्, एतदः रूपं समीपतरवर्ति, अदसः रूपं विप्रकृष्टं, तदिति परोक्षे विजानीयात्। एवं यदि सन्निकृष्टपदार्थः यदि इदमः अर्थः, सन्निकृष्टः नाम समीपे विद्यमानः। परन्तु इदानीम् इदं शब्देन विद्यमानपरकेण, विद्यमानार्थपरेण इदं शब्देन कौमुद्याः यदि निर्देशः तर्हि असङ्गतः। कौमुदी इतः परमेव कर्तव्या। इदं शब्देन यदि इतः परं कर्तव्या तर्हि इदं शब्देन निर्देशः न भवति। यदि इदं शब्देन निर्देशः साधुः तर्हि इतः परं कर्तव्यस्य आवश्यकता नास्ति इति। एवञ्च किम् उत्तरम् इति प्रश्नः। तदानीं वदति न बहिः यद्यपि ग्रन्थत्वेन बाह्यग्रन्थत्वेन न निर्देशः, तथापि बुद्धौ विद्यते। यः ग्रन्थकर्ता विद्यते सः तस्य सर्वोपि विषयः बुद्धौ स्यात्। बुद्धौ सत्येव तस्य बहिः प्रकाशनं भवति। अतः इदं शब्देन बुद्धिस्तस्य परामर्शः। अत्रैव बौद्धपदार्थः आरब्धः। बुद्ध्याः विषयीकरणात् इयमिति निर्देशः।
तदनन्तरं सिद्धान्तप्रकाशकत्वेन अतिदुरूहग्रन्थान्तरेभ्यः सिद्धान्तज्ञाने जायमानस्य क्लेशरूपसन्तापस्य शामकत्वेन च कौमुदी सादृश्यं वैयाकरणसिद्धान्ताः अत्र ग्रन्थे वैयाकरणसिद्धान्ताः उच्यन्ते। तर्हि सिद्धान्तान् अयं कौमुदी इति निर्दिशति। कौमुदी तावत् चन्द्रे विद्यमानः कश्चन धर्मः, प्रकाशरूपः धर्मः, गुणः, सः चन्द्रे एव स्यात् कौमुदी, सा ग्रन्थे न स्यात्। परन्तु ग्रन्थे ये सिद्धान्ताः सन्ति तान् सिद्धान्तान् कौमुदी इति कथं निर्दिशति? कौमुदी सदृशत्वात् कौमुदी, कौमुदी इव कौमुदी, कौमुदी इव यत् विद्यते तदपि कौमुदी एव इति तत्र कौमुदी इव कौमुदी सदृशम् अस्ति। एतत् कथं, केन प्रकारेण सादृश्यं? सादृश्यं नाम किञ्चित् प्रकारकमेव किल। सर्वैः अपि प्रकारैः यदि सादृश्यं विद्यते तर्हि सादृश्यं न, तदेव तत् अभितः यदि पूर्णतः यदि सादृश्यं तर्हि तदेव। किञ्चित् प्रकारमाश्रित्य यदि सादृश्यं तदानीमेव तुल्यत्वम् इति वदन्ति। भवति वा? इदानीं तावत् किमर्थं सिद्धान्तान् कौमुदी इति निर्दिशति इति पृष्टे कौमुदी सादृश्यं किं किं प्रकारमाश्रित्य इति पृष्टे वदति। कौमुदी किं करोति? प्रकाशयति। अयमपि ग्रन्थः प्रकाशयति, अयं ग्रन्थः सिद्धान्तान् प्रकाशयति, सा कौमुदी वस्तूनि प्रकाशयति। एवञ्च प्रकाशकत्वसाधर्म्यात् सिद्धान्ताः कौमुदी शब्देन निर्दिष्टाः, सिद्धान्तप्रकाशकत्वेन। पुनश्च कौमुदी किं करोति? तत्र प्रकाशः न केवलं प्रकाशः, विलक्षणगुणविशिष्टः प्रकाशः। अत्रापि प्रकाशः विद्यते, सार्च्तः अपि प्रकाशः आगच्छति, सः प्रकाशः अन्यः, चन्द्रिकाप्रकाशः अन्यः। अत्र तावत् केवलं रूपप्रकाशकत्वमेव अस्ति, वस्तुप्रकाशकत्वमेव विद्यते। तत्र तावत् न केवलं वस्तुप्रकाशकत्वं, किञ्चित् क्लेश अपहन्तृत्वमपि अस्ति। तत्र कीदृशक्लेशः इत्युक्ते तत्र बहिः किम् आतपे सञ्चारेण यः शरीरस्वेदादिकं यत् सम्पादितं तादृशस्य स्वेदस्य तावत् निवारणं करोति सा चन्द्रिका। इदं तावत् अतिदुरूहग्रन्थान्तरेभ्यः सिद्धान्तज्ञाने अतिदुरूहग्रन्थान्तराणि महाभाष्यं, वार्तिकं, सूत्रं, प्रौढमनोरमा इत्यादयः ग्रन्थाः अतिदुरूहग्रन्थाः, अतिदुरूहग्रन्थाश्च अन्याः अतिदुरूहग्रन्थाः अतिदुरूहग्रन्थान्तराणि। तेभ्यः सिद्धान्तज्ञानं जातं, जानामि, परन्तु कश्चन क्लेशः अनुभूयते मया इति वदति। सिद्धान्तज्ञाने जायमानस्य क्लेशः जातः अथवा जायमानः क्लेशरूपसन्तापस्य, वस्तुतः प्रातःकाले सन्तापः एव जातः, सः सन्तापः रात्रौ चन्द्रिकया अपगच्छति। अत्र तावत् बुद्धिक्लेशः ரொம்ப டஃப்பாக இருக்குது பண்ணுறான். அப்போ தாதிருஷ क्लेशरूपसन्तापस्य शामकः विद्यते अयं ग्रन्थः, सापि कौमुदी शामिका विद्यते। एवञ्च शामकत्वसादृश्यात् कौमुदी सादृश्यं, शामकत्वमादाय कौमुदी सादृश्यम्। अनेन भवति एतावता मङ्गलश्लोकेन किं ज्ञापितम् इत्युक्ते अनेन वैयाकरणसिद्धान्ता विषयाः अनुबन्धचतुष्टयं वदामः। किं तत् आरम्भः? विषयश्चाधिकारी च सम्बन्धश्च प्रयोजनम्। विषयश्चाधिकारी च सम्बन्धश्च प्रयोजनं विनानुबन्धं ग्रन्थादौ मङ्गलं न प्रशस्यते।
अनुबन्धं विनानुबन्धं यद् चतुष्टयमेव अनुबन्धमित्युच्यते अनुबन्धचतुष्टयं विना मङ्गलं यदि क्रियते तत् न प्रशस्यते अत्र मङ्गलं यत् अनुबन्धचतुष्टयं विद्यते वा आम् वैयाकरणसिद्धान्ताः विषयाः तज्ज्ञानं वैयाकरणसिद्धान्तविषयकज्ञानं भवति किल तदेव ज्ञानं प्रयोजनं तज्जिज्ञासुः अधिकारी प्रतिपाद्य प्रतिपादकभावः सम्बन्धः प्रतिपाद्य प्रतिपादकः ग्रन्थः प्रतिपाद्याः वैयाकरणसिद्धान्ताः इत्यादि सूचितम् अयून् येषां क्रमबोधकत्वेपि आदिरन्त्येन इत्यनेन एकवाक्यतया वृत्तिपरिच्छेदकत्वेन संज्ञासूत्रत्वं क्रमस्य संज्ञाद्वारैव उपयोगात् अयून् सूत्राणि कति विधानि इति पृष्टे षड्विधानि षड्विधान्यतमत्वं सूत्रत्वम् इति वदामः अयून् माहेश्वरसूत्रं तत् षड्विधेषु कथमं सूत्रमेतत् इति पृष्टे संज्ञासूत्रमेतत् इति नागेशः वदति कथं संज्ञासूत्रत्वम् इति पृष्टे वृत्तिपरिच्छेदकत्वेन तत्र वृत्तिपरिच्छेदकानि सन्ति एतानि सूत्राणि तत्र इको यणचि इत्यत्र इक् इति विद्यते इक् नाम किम् इति पृष्टे अयून् इति एतत् सूत्रं तस्य उपकारकं स्यात् एवञ्च विधिसूत्रेषु संक्षिप्तवृत्तिशब्देन संक्षिप्तपदं स्वीक्रियताम् वृत्तिः तावत् इदानीं कृदन्तं तद्धितान्तम् इति वदन्ति तत्सर्वं कथमस्ति संक्षिप्तमस्ति संक्षिप्तशरीरकं भवति इक् इति संक्षिप्तं विद्यते तस्य परिच्छेदकं कम् इति पृष्टे एतत् सूत्रमेव परिच्छिनत्ति इक् नाम किम् इति तावत् इक् इति अयम् अण् इत्यस्मात् भिन्नः कथम् इत्युक्ते इक् शब्देन ईवूर् इति एते शब्दाः निर्दिश्यन्ते अभिधीयन्ते इति वृत्ति अयम् एकः अर्थः प्रवृत्तिपरिच्छेदकत्वेन इत्यपि वक्तुं शक्नुमः तदनन्तरं वदामि वृत्तिपरिच्छेदकत्वेन संज्ञासूत्रत्वं कथं वृत्तिपरिच्छेदकत्वम् आदिरन्त्येन इत्यनेन एकवाक्यतया इदानीं मया तावत् किं सूत्रम् इको यणचि इति उक्तम् आदिरन्त्येन इति सूत्रं मुख्यम् आदिरन्त्येन इति सूत्रेण किं विधीयते किम् इक् अण् इण् उण् इत्यादि प्रत्याहाराः तेन सूत्रेण क्रियन्ते अन्त्येन इता सहितः आदिः मध्यगानां स्वस्य च संज्ञा स्यात् पश्यतु वयमपि पाठयामः शिष्याः अपि अहं सः सम्यक् ज्ञातं सः इति वदन्ति अग्रे गच्छामः परन्तु तस्य वयं कथं पाठयामः तत् सूत्रं किं बोधयति प्रत्याहारः कथं करणीयः इति बोधयति इति वयं वदामः परन्तु तथा कथयति वा तत् सूत्रं तथा नास्ति किं कारणम् इत्युक्ते यदि तत्सूत्रं प्रत्याहारः कथं करणीयः इति तत्सूत्रं वदति इति यदि वक्तव्यं तर्हि सूत्रार्थः एवं स्यात् भोः छात्र अन्त्येन इता सह आदिं वर्णं योजय एवञ्च अयून् इत्येतत् अन्त्येन इता नकारेण साकम् आदिमं वर्णम् अकारं योजय तर्हि अण् इति भवति इदानीं द्वावपि इत्युक्ते अन्त्यः नकारः आदिः अकारः द्वावपि किं कुरुतः इति पृष्टे मध्यगानां स्वस्य च संज्ञा स्याताम् अथवा द्वावपि इति न वक्तव्यं
अन्त्येन इता यदा आदिः सहितः भवति सः आदिः किं करोति प्रथमम् एवं वक्तव्यं यदि तावत् अनेन सूत्रे प्रत्याहारः कथं करणीयः इति एतत् सूत्रं वदति इति एवं रीत्या यदि व्याख्या कर्तव्या तर्हि तस्य सूत्रस्य अर्थः कथं स्यात् अन्त्येन इता सः आदिः मिलितः भवति अथवा अन्त्येन इता सः आदिं मेलय तदानीं किञ्चित् रूपं सिद्ध्यति तच्च रूपम् इत्युक्ते तदानीं सः आदिः मध्यगानां स्वस्य च संज्ञा स्यादिति तथा नास्ति तत् सूत्रं किं वदति अन्त्येन इता सहितः आदिः मध्यगानां स्वस्य च संज्ञा स्यात् इत्येव वदति तर्हि पश्यतु प्रत्याहारः कथं करणीयः इति एतत् सूत्रं न प्रतिपादयति किं प्रतिपादयति अष्टाध्याय्यां यदि एतादृशशब्दाः तव दृष्टिपथम् आगच्छन्ति तर्हि ते शब्दाः एतादृशाः इति निबोधय इति वदति सूत्रस्य अर्थं पश्य अन्त्येन इता सहितः आदिः अष्टाध्याय्यां यत्र यत्र उपलभ्यते सः आदिः मध्यगानां स्वस्य अन्त्यस्य वर्णस्य च मध्ये ये सन्ति तेषां वर्णानाम् अयम् आदिः संज्ञा भवति स्वस्य च संज्ञा भवति तर्हि किं करोति इत्युक्ते अडयाळं काण्मिक्किरदु इदु प्रत्याहाரம் எப்படி பண்ணனும்னு ஒன்றும் சொல்லி தரல நாம பசங்களுக்கு எப்படி சொல்ல பிரத்யாகாரம் எப்படி தெரியுமா பண்ணணும் அப்படி ஒரு ஸ்கிப் பண்ணிடுறோம் நாம அப்போ சூத்திரம் என்ன பண்ணுது அப்படியா போடா நீ போய் அஷ்டாத்தியாயம் முழுக்க தேடுறான்றான் वृद्धिरादैचिन्ना सर ऐचिन् ऐच आदिः वा आं सर ऐ औचित्यत्र आदिः तत्र तावत् चकारः इत्संज्ञकः अन्त्यः अस्ति एवञ्च सः ऐकारः चकारेण सहितः ऐकारः मध्ये विद्यमानस्य औकारस्य स्वस्य च संज्ञा भवति तर्हि अम् ऐच् इति एतत् पदं श्रूयते किल तत्पदं संज्ञासूत्रम् इति बोधयति इदं सूत्रं वयं छात्राणां समीपे कथं किं कुर्मः इति अनेन सूत्रेण प्रत्याहारः कथं कर्तव्यः इति पाणिनि तथा न उपदेशति सः ஆனால் அந்த பையனுக்கு அப்படி சொன்னதுனால புரியும் அந்த வயசில் அசத்திய வர்த்தனை ஸ்தித்வா தத்த சத்தியம் சமீகத்தேன்னு அங்கே அப்படி தான் சொல்லி ஆகணும் வேறு வழி இல்லை அங்கே வேறு மாதிரி இது மாதிரி சொல்லு அவன் என்ன சார் பிடிக்கும் அப்போ நீ பாணினி எங்கங்கள் இங்கே எப்படி தெரியுமா பிரயோகம் பண்ணும் அஷ்டாத்தியாயாம் ஏதாதிஷ பிரயோகாः கதி சந்தி இது சம்பூர்ணதையா பஷ்ய திருஷ்டுவா ஆகச்சஸ்வா அவனுக்கு என்ன பண்ணணும் ஐச்சு இந்த கேட்டகிரின்னு அவனால் கண்டுபிடிக்க முடியாது ஏன்னா அவன் அப்போ தான் மாஹேஸ்வர சூத்திரமே படிச்சிருக்கான் அப்போ நீ என்ன பண்ண மாஹேஸ்வர சூத்திரே ये अन्त्यवर्णाः दृश्यन्ते ते वर्णाः अष्टाध्याय्यां यदि कुत्रापि यदि दृश्येरन् तर्हि तत्र तेन अव्यवहितपूर्वः वर्णः अत्र माहेश्वरसूत्रे कुत्र अस्ति एकवारं पश्य एवञ्च सः तेन सहितः सन् इतरेषां संज्ञा भवति एवञ्च एतादृशप्रयोगाः ऐच् इक् इण् इत्येतादृशप्रयोगाः एतादृशशब्दाः संज्ञाशब्दाः इति बोधयति एतादृशशब्दानां संज्ञात्वं बोधयति इदं सूत्रम् अवगतं वा तर्हि यदि तत्र संज्ञात्वमपि बोधयति तासां संज्ञानां संज्ञिनः के इति तदपि बोधयति एतादृशरीत्या वृत्तिपरिच्छेदकानि सन्ति एतानि सूत्राणि कानि सूत्राणि माहेश्वरसूत्राणि आदिरन्त्येनेत्यनेन चतुर्दश आदिरन्त्येन इत्यनेन एकवाक्यतया कथम् एकवाक्यता आदिः इत्युक्ते कः आदिः इति कस्य आधारेण वक्तुं शक्नुमः माहेश्वरसूत्रस्य आधारेण एवञ्च आदिः नाम कः इति तादृश तत्र वृत्तिपरिच्छेदकत्वं कस्य विद्यते अस्य एतेषां सूत्राणां विद्यते
अन्त्येन इत्युक्ते अन्त्यत्वं कस्य कस्य विद्यते इति एतत् सूत्रम् आधारीकृत्य एव वक्तव्यम्। इत्संज्ञकाः के इति तदपि एतत् सूत्रस्य आधारेण एव। अतः आदिरन्त्येनेत्यनेनैकवाक्यतया येषाम् एकवाक्यता इत्युक्ते एकवाक्यता इत्युक्ते येषां सूत्राणां तेन सूत्रेण साकम् एकवाक्यता। अयून् ऋलुकिति सर्वेषां सूत्राणां। तर्हि कथम्? अयून् इत्यत्र आदिः, अयून् इत्यत्र अन्तेन यदा सहितः, कुत्र सहितः? अण् ईणो तन्न उरन्रपरः इत्यत्र अण्। एवञ्च इदं सूत्रं किम्? आदिरन्तेन अन्त्येन नकारेण सहितः आदिः अकारः, अयून् इत्यत्र विद्यमानः अकारः मध्यगानाम् इ उ इत्यनयोः स्वस्य च संज्ञा स्यात् इत्येवं रीत्या एतेषां सूत्राणां तत्र अन्वये जाते एव अन्वयः आवश्यकः। तदानीमेव आदित्वं वक्तुं शक्नुमः, तदानीमेव अन्त्यत्वं वक्तुं शक्नुमः। आदित्वम् अन्त्यत्वं तावत् किञ्चित् आदाय एव किल भवति। सत्यं। तत्रापि अयून् इत्यत्र इन् इति प्रत्ययः विद्यते। तत्र कथम् इकारस्य आदित्वम् इत्युक्ते तत्र अस्माकं ग्राह्यत्वेन अकारं त्यक्त्वा इवुन् इत्येव अंशः ग्राह्यः विद्यते, आदित्वं सम्भवति। एवं सर्वत्र अत्र सर्वत्र तावत् सूत्रम् आधारीकृत्य आदित्वं न, अपि तु स्वापेक्षित अंशमादाय आदित्वम् अन्त्यत्वं च। अन्त्यत्वं तावत् सूत्रप्रयुक्तमेव, सूत्राधारितमेव अन्त्यत्वम्। आदित्वं तावत् अपेक्षितांशमादाय। तत्सर्वम् अधः आगमिष्यति। अनेन इत्यनेन ऐकवाक्यतया वृत्तिपरिच्छेदकत्वेन। तर्हि संज्ञासूत्रम् आदिरन्तेन सहेता इति इतरसंज्ञासूत्रापेक्षया अस्य संज्ञासूत्रस्य भेदः विद्यते। इतरसंज्ञासूत्रेषु तावत् संज्ञा अपि निर्दिश्यते, संज्ञी अपि निर्दिश्यते। अत्र संज्ञा न निर्दिश्यते। एतादृशशब्दाः संज्ञाः इति संज्ञाशब्दानां जातिः निर्दिश्यते। एवं जातीयकाः संज्ञाशब्दाः इत्युक्ते येषु शब्देषु अन्त्यः इत्संज्ञकः विद्यते, अन्यः कश्चन आदिः अपि विद्यते, तादृशशब्दाः संज्ञाशब्दाः। अवगतं वा? इदानीं वृद्धिरादेच् इति सूत्रे वृद्धिः इति संज्ञा अपि निर्दिश्यते, आदेच् इति संज्ञी अपि निर्दिश्यते। अत्र तावत् संज्ञा अपि न निर्दिश्यते, संज्ञी अपि न निर्दिश्यते। एवं जातीयकाः संज्ञाशब्दाः, एवं जातीयकाः संज्ञिनः इति सामान्यतया निर्दिश्यते। अवगतं वा? वृत्तिपरिच्छेदकत्वेन संज्ञासूत्रत्वं। तदनन्तरं ननु अनेन सूत्रेण क्रमः एव निर्दिश्यते इति केचन वदन्ति। इत्युक्ते लोके वर्णानां क्रमः कोऽपि अस्तु, केनापि प्रकारेण क्रमः अस्तु। व्याकरणशास्त्रे तावत् क्रमः अ इ उ ऋ ल इति एवमेव क्रमः। अमुं क्रममाश्रित्य एव अस्मिन् व्याकरणे शब्दाः अनेनैव क्रमेण आश्रीयन्ते। यदि अयमेव क्रमः आद्रियते तदानीमेव अस्माकम् इष्टसिद्धिः भवति। इवुन् ऋलुक् इत्यत्र यदि यवरट् लन् इति विद्यते, यण् लोके तावत् यार लाव इति विद्यते। अत्र तावत् याव राल इति। एवं तन्मास्तु, एतत् स्वीकरोतु। प्रसिद्धं सम्यक् बुध्यते किल। एवं लोकेपि एवं ए ओ ऐ औ ದಂಡ वर्तते। ए ऐ ओ सत्यं सत्यं। अत्र पश्य, क्लेशं पश्य। यदि लोकक्रमः आद्रियते तर्हि तत्र इणो यण् तत्र श्रमः भवति, इकः यण् इत्यत्रापि श्रमः भवति। तर्हि उकारस्य स्थाने कः भवति? रेफः भवति।
सम्प्रसारणप्रकरणे अपि तादृश क्लेशः भवति। अतः क्रमः एव बोध्यते माहेश्वरसूत्रेण। क्रमबोधने एव तात्पर्यं। संज्ञासूत्रत्वं नास्ति इति केचन वदन्ति। ननु भोः एकाक्रिया व्यर्थकरी बभूव इतिवत् एतेषां क्रमबोधकत्वमपि भवतु, संज्ञासूत्र उपकारित्वात् संज्ञासूत्रमपि अस्तु इति वदति। क्रमबोधकत्वे आदिरन्तेनेत्यनेनैकवाक्यतया वृत्तिपरिच्छेदकत्वेन संज्ञासूत्रत्वं क्रमस्य संज्ञाद्वारैव उपयोगात्। केवलं क्रमः विद्यते, किमर्थम् अकारः उच्चार्यते ननु अस्माकं कुलधर्मः। किमर्थं तावत् यवरट् यारालाव इति न उच्यते, यवरट् पाणिनिसम्प्रदायः तथा प्रश्नः मास्तु इति। केवलं क्रमस्य बोधने फलं नास्ति एवमपि वक्तुं शक्नुमः, तथापि वक्तुं शक्नुमः। अस्माभिः एवं चिन्त्य तावदेव इत्युक्ते तत् उचितं नास्ति। अगतिकगत्या एव तादृश उत्तरम् अस्माभिः आश्रियते। यदि गतिः विद्यते, गतिः तावत् अन्वेषणीया। तर्हि यदि पश्यामः अयं क्रमः कुत्र उपयुज्यते इत्युक्ते संज्ञायाम् उपयुज्यते। कुत्र? इदानीं यण् इत्युक्ते यारा लावा इत्यपि स्वीकर्तुं शक्नुमः, यावा राला इत्यपि स्वीकर्तुं शक्नुमः इति चेत् मया पूर्वम् उक्तवत् दोषः। तर्हि संज्ञा क्रमः किमर्थं पश्यतु, तत्र माहेश्वरसूत्रे क्रमबोधनम् अन्यत्, संज्ञासूत्रेषु ननु विधिसूत्रेषु संज्ञाशब्देन प्रत्याहारेण संज्ञिनां ग्रहणक्रमः अन्यः। माहेश्वरसूत्रे वर्णानां क्रमः निर्दिश्यते, सः केवलम् उपदिष्टः इति कारणात् अङ्गीकुर्मः तत्। परन्तु संज्ञासूत्रैः प्रत्याहारसूत्रैः वर्णानां समये अयमेव क्रमः आदर्तव्यः इति न। इति चेत् अयं क्रमबोधनम् इदं व्यर्थं स्यात्। एवञ्च किमर्थं क्रमः बोध्यते इत्युक्ते संज्ञासूत्रेषु अनेनैव क्रमेण निर्वाहः स्यात्। तर्हि क्रमबोधनं किमर्थं? संज्ञासूत्रैः ये वर्णाः बोध्यन्ते तेषु अपि बोध्यमानेषु वर्णेषु अयमेव क्रमः आदर्तव्यः इति तदर्थम्। एवञ्च अवश्यम् एतेषां सूत्राणां संज्ञासूत्रेण साकम् एकवाक्यता आवश्यकी एव, तदानीमेव क्रमबोधनं सफलं भवेत्। क्रमस्य संज्ञाद्वारैव उपयोगात्, अन्यथा भवति। अन्यथा पश्यतु, माहेश्वरसूत्रे आ इ उ ऋ ल इति अस्ति, दृष्टं वा? इतः परं वृद्धिरादेश इति पठामः, तत्र एतत् सर्वं विस्मर इत्युक्ते न किल। संज्ञाद्वारा एव क्रमस्य उपयोगः। संज्ञा इति एतत् द्वारं यदि न स्यात् तर्हि क्रमः व्यर्थः भवति। एकवाक्यता च आदिरकारादिः अन्तेनेता तत्सदृशेन नकारादिना सह उच्चार्यमानः आद्यन्ताक्षिप्तानां संज्ञा। एकवाक्यता इत्युक्ते इदं वाक्यं तेन वाक्येन सह अन्वेति इत्युक्ते तत्र विद्यमानैः कैश्चित् पदैः साकम् अत्र विद्यमानानि पदानि क्रमेण यथोचितम् अन्वियन्ति। कथम्? आदिः इति अस्ति, आदिः अन्त्येन सह इता इत्युक्ते आदिः अकारः अयून् सूत्रं तत्र गच्छति। आदिः आ अन्त्येन नेन सहितः मध्यगानां मध्यगयोः इकार उकारयोः स्वस्य अकारस्य च संज्ञा स्यात् इति एकवाक्यतानन्तरं सम्पद्यमानं सूत्रं स्पष्टं भवति। तर्हि यदि एवं सूत्रं स्यात् तर्हि इदं सूत्रं तत्र एकवाक्यताम् आपद्येत किल। एवं रीत्या एकवाक्यता च आदिः अकारादिः इति वदति। तर्हि अस्माभिः किं वक्तव्यम्? आदिरन्तेन सहिता इति सूत्रं यदा इणोयन् इति लक्ष्ये प्रवर्तते तदानीम् आदिः इकारः अन्त्येन लण् सूत्रस्थनकारेण इति वक्तव्यम्।
अच् इत्यत्र आदिः अकारः अन्तेन चकारेण एवञ्च एतत् संज्ञासूत्रं यस्मिन् विधिसूत्रे संज्ञासूत्राणां कुत्र उपयोगः विधिसूत्रेषु एव वयं किं कुर्मः सामान्यतया पाठयामः सामान्यतया पठामः यथोदेशपक्षवत् वस्तुतः कार्यकालपक्षे एव एतेषाम् अन्वयः यथोदेशपक्षेपि नागेशः किं वदति विधिसूत्रं सर्वम् अत्र आनीय व्याख्या कर्तव्या इति वदति एकवाक्यता च आदिर् अकारादिरन्त्येन तत्सदृशेन आदिः अन्त्येन इता तत्सदृशेन नकारादिना नकारादिना इत्युक्ते अयुन् इत्यत्र नकारः तत्सदृशेन इति किमर्थम् उक्तवान् इति व्याख्यां दृष्ट्वा वदामि नकारादिना सः उच्चार्यमाणः आद्यन्ताक्षिप्तयोः प्रकृति इकार उकारयोः अन्यत्र आद्यन्ताक्षिप्तानां बहूनां संज्ञा इति सौजसित्यादीनामप्येतदेकवाक्यतया सुबादिसंज्ञासूत्रत्वं स्वादिविधायकत्वं चेति बोध्यम् इदानीम् आदिरन्त्येन इति एतत् सूत्रं विद्यते किल तस्मिन् सूत्रे अयून् इत्यादि सूत्राणाम् एव एकवाक्यता इति न एतादृशसंज्ञाः याः सन्ति तदुपयोगिनाम् अनेकेषां सूत्राणाम् अत्र एकवाक्यता भवति उदाहरणं किम् इदानीं सुप् इति वदति सुप्तिङन्तं पदम् इति सुप् एवञ्च सुप् इत्यत्र सुप्तिङन्तं पदम् इति तावत् पदसंज्ञासूत्रं तत्र एतत् संज्ञासूत्रं गच्छति किं संज्ञासूत्रम् आदिरन्तेन संहिता इति गच्छति तत् किं वदति आदिः सु इत्ययम् अन्त्येन पकारेण सहितः सन् मध्यगानाम् औजस् इत्यादीनां स्वस्य च सु इत्यस्य च संज्ञा स्यात् इति आदिरन्तेन इति सूत्रं तावत् सुप् इत्यस्य संज्ञात्वं बोधयति तदर्थान् अपि बोधयति तदर्थान् संज्ञिनः एते संज्ञिनः इति संज्ञिनः अपि बोधयति आदिरन्तेन संहिता यदि एवं बोधयेत् त्वया कथम् अर्थः वर्णितः आदिः सु इत्ययम् इति उक्तं सु इति अयम् आदिः इत्युक्ते माहेश्वरसूत्रेषु सु इति कोऽपि नास्ति किल तर्हि सौजसमौक्षस्यति सूत्र पाणिनिसूत्राणि सन्ति किल पाणिनिसूत्रमस्ति किल तस्य सूत्रस्यापि अत्र एकवाक्यता तद्वत् तिप्तस्जिसिप्तस्त इति तेषामपि अत्र एकवाक्यता न केवलं आदिरन्तेन संहिता इति सूत्रेण माहेश्वरसूत्राणामपि एकवाक्यता सौजसमूट् इति सुप्रत्यय विधिसूत्रस्यापि एकवाक्यता तिप्तस्जि इति तिङ्प्रत्यय विधिसूत्रस्यापि एकवाक्यता न केवलम् अन्यदपि अन्येपि केचन प्रत्याहाराः सुट् इति विद्यते तदपि सुट् इत्युक्ते सु इत्यारभ्य टकारपर्यन्तम् एतदतिरिच्य पाणिनिसूत्रेषु एव केचन प्रत्याहाराः सन्ति सूत्रेषु एव केचन प्रत्याहारः तस्मिन् सूत्रे अयम् इकारः अस्ति अस्मिन् सूत्रे टकारः अस्ति उभयोः मेलनेन अयं प्रत्याहारः तेषामपि तत्र एकवाक्यता इदानीं न स्मरामि अनन्तरं वदामि अहं सौजसित्यादीनामपि एतदेकवाक्यतया किमस्ति इत्युक्ते तत्र तृच् तृन् इति प्रत्ययः विद्यते किल अप् तृन् तृच् तत्र सः प्रत्याहारः इति वदति न प्रत्ययः सः प्रत्याहारः अन्यत्र कुत्रापि नुळ् तृचौ इत्यत्र तृ इति विद्यते नुळ् तृचौ इति तृ इति विद्यते अन्यत्र कस्मिंश्चित् नकारः विद्यते उभयोः मेलनेन तृन् इति वदति तर्हि मध्ये विद्यमानानां ग्रहणम् इति वदति सूत्राणां प्रथमं ग्रहणं
तदनन्तरं तावत् सूत्राणां ग्रहणेन कोऽपि किमपि फलं नास्ति इति कृत्वा विद्यमानप्रत्ययानां ग्रहणं भवति। अवगतं वा? एवमपि अस्ति। सोजसित्यादीनामप्येतदेकवाक्यतया सुबादिसंज्ञासूत्रत्वं स्वादिविधायकत्वं च इति बोध्यम्। सुबादिसंज्ञासूत्रत्वं सोजसित्यादीनामपि संज्ञासूत्रत्वं सर्वेपि किं वदेयुः? सौजसमोट् इति सूत्रं तावत् स्वादिविधिसूत्रमिति। विधिसूत्रत्वम् अङ्गीकुर्मः, संज्ञासूत्रत्वमपि अस्ति। कथं संज्ञासूत्रत्वं? संज्ञासूत्रेण साकं मेलनात् संज्ञासूत्रत्वं। किं तद् संज्ञासूत्रम्? आदिगन्तिरेण सहितं संज्ञासूत्रम्। अनेन संज्ञासूत्रेण वृत्तिपरिच्छेदकत्वेन मेलनात् तेषां तस्य सोजसमोट् सूत्रस्य संज्ञासूत्रत्वमपि अस्ति। स्वादिप्रत्ययानां विधानात् प्रातिपदिकात् स्वादिप्रत्ययाः विधीयन्ते, अतः विधिसूत्रत्वम्। एतदुभयं व्याकरणशास्त्रे अङ्गीक्रियते। मीमांसायां तावत् वाक्यभेदप्रसङ्गः इति वदेयुः, तत् नास्ति। सौजसित्यादीनामप्येतदेकवाक्यतया सुबादिसंज्ञासूत्रत्वं स्वादिविधायकत्वं चेति बोध्याम्। येषु संहितायाः अविवक्षया न संहिता कार्यम्। इदानीम् अ इ उ इत्यत्र अकार इकारयोः सन्धिः, गुणसन्धिः कर्तव्यः। ये उ इत्यत्र येचोयवायावः इति अयादेशः, तर्हि अयुन् इत्यत्र किं भवति? अयुन् इति स्यात्। कर्तव्यं किल इति पृच्छति। तदानीं संहिता नाम सन्धिः। संहिता एकपदे नित्या, नित्या धातूपसर्गयोः, नित्या समासे, वाक्ये तु सा विवक्षामपेक्षते। माहेश्वरसूत्रेषु तत्र पश्यतु, यदि एकपदं तर्हि संहिता नित्या। अयि उन् इति एकं पदं नास्ति। धातूपसर्गयोः तत्र आ इति धातुः, उ इ इति उपसर्गः तथा न। एवञ्च संहिता नित्या, संहितायाः नित्यत्वं नास्ति। समासः अपि नास्ति। एवञ्च एतत् किम्? एकं वाक्यम्। आ इ उ न इति पृथक् पृथक् पदम्। एवञ्च पृथक् पृथक् यदि पदम् अस्ति तर्हि तत्र वाक्यं, वाक्ये सन्धिः विवक्षानुरोधेन भवति इति। अत्र पृथक् पृथक् पदं। सन्धिः यदि अपेक्षते इत्यत्र, सन्धिः न अपेक्षते इति अत्र इति। एवं कथंचित् येषु संहितायाः अविवक्षया, संहितायाः विवक्षा नास्ति इति कारणात् न संहिता। अनुकरणत्वेन सौत्रत्वाच्च वर्णेभ्यः न विभक्त्युत्पत्तिः, कारप्रत्ययोऽपि न बाहुलकात्। तदनन्तरं तत्र किमर्थं विभक्त्युत्पत्तिः? अयुन् इत्यत्र अह। यदि पृथक् पृथक् पदं, वाक्यम् इत्युक्ते पृथक् पृथक् पदत्वं स्यात्। यदि पृथक् पृथक् पदत्वं तर्हि सुबन्तत्वं स्यात्। यदि सुबन्तत्वं तर्हि सुबुत्पत्तिः स्यात्। तर्हि अह, इः, उः, न, ऋः, ऋ इति न भवति। आ क इति स्यात्। एवं किल वक्तव्यं? किमर्थं सुबुत्पत्तिः नास्ति इति वदति। अनुकरणत्वात् तत्र अनुकरणशब्दाः एते ढडड टटटट इति आगतं किल, तस्य शब्दस्य अनुकरणम्। अनुकरणशब्देषु तावत् विभक्तिप्रत्ययस्य उत्पत्तिः न भवति, अतः विभक्तिः एवञ्च अनुकरणशब्दानाम् अनुकार्यशक्तिः तद्भिन्ने शक्तिः नास्ति इति कारणात् अनुकार्य अनुकरणयोः अभेदत्वात् स्वाभिन्नवाचकत्वस्य अभावात् अनर्थकत्वात् तत्र सत्यम्। अनुकरणत्वेन ननु अनुकरणत्वे अपि अनुकरणः अनुकार्यात् भिन्नः इति पक्षे सुबुत्पत्तिः स्यात् किल इति चेत् सौत्रत्वात्। तत्र सूत्रं तत्र आ इति एकं सूत्रं, सूत्रे तावत् तदनुरोधेन विभक्त्युत्पत्तिः भवति अथवा न भवति, निर्बन्धः नास्ति। सौत्रत्वात् वर्णेभ्यः न विभक्त्युत्पत्तिः। तर्हि एते सर्वेपि के इत्युक्ते
पृथक् पृथक् पदानि आ इति पृथक् पदं विभक्त्युत्पत्तिः न विभक्त्यन्तत्व अभावेपि पदतुल्यत्वम् एवं च वाक्यत्वं पदसमुदायः इति तादृशरीतिः मास्तु पदमपि नास्ति तर्हि तत्र शब्दानां समुदायः सः भवतु आ इति कः निर्दिश्यते आ इत्यनेन अकारः निर्दिश्यते इ इत्यनेन इकारः निर्दिश्यते आ इति कश्चन श्रूयते श्रुतस्य तस्य कः अर्थः आ इत्येव अर्थः अवगतं वा तर्हि तस्य तेषाम् आ इत्यादीनां वर्णपरकत्वं यदि वर्णपरकत्वं तर्हि कारप्रत्ययः योजनीयः वर्णात् कारः अकारः इकारः इति तर्हि अत्रापि कारप्रत्ययः स्यात् किल इति पृच्छति तदानीं कारप्रत्ययोपि न बाहुलकात् कारप्रत्ययः नियमेन स्यात् इति न निर्बन्धः बहुलं कारप्रत्ययः भवति भवति न भवति तदेव यदि तु उपजीव्यविरोधात् सन्धिः न तथा हि अजादिसंज्ञाग्रहकाले इति कश्चन अभिप्रायः कश्चन आक्षेपः तस्य समाधानम् अनन्तरं पश्यामः।